अरुशङ्कापर्दिनम् अरुशङ्कापर्दिनम् कपर्दिनम् कपर्दिनम् कपर्दिनमरुषम् अरुषमारुषम् अरुशङ्कापर्दिनम् अरुशङ्कापर्दिनम् कपर्दिनमरुषमारुशङ्कापर्दिनम् त्वेषम् त्वेषङ्कापर्दिनमरुषमारुशङ्कापर्दिनम् त्वेषम् कपर्दिनम् त्वेषम् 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 त्वेषङ्कापर्दिनम् कपर्दिनम् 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 त्वेषम् कपर्दिनम् त्वेषम् त्वेषङ्कापर्दिनम् कपर्दिनम् त्वेषम् रूपम् रूपम् त्वेषङ्कापर्दिनम् कपर्दिनम् त्वेषम् रूपम् त्वेषम् रूपम् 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 त्वेषम् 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 रूपम् त्वेषम् रूपम् रूपम् त्वेषम् त्वेषम् रूपम् नमसा नमसा रूपम् त्वेषम् त्वेषम् रूपम् नमसा रूपम् नमसा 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 रूपम् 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 नमसा रूपम् नमसा नमसा रूपम् रूपम् नमसा निनि नमसा रूपम् रूपम् नमसानि नमसानि निनि निनमसा नमसा नमसा नमसानि नमसानि नमसा नमसानि क्वायामहे क्वायामहे निनमसा नमसानि क्वायामहे निक्वयामहे क्वयामहे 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 निनि निक्वयामहे निक्वयामहे क्वयामहे निक्वयामहे क्वयामहे निक्वयामहे हस्ते बिभ्रते बिभ्रद्धस्ते बिभ्रद्धस्ते हस्ते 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 बिभ्रते हस्ते बिभ्रत् बिभ्रत् हस्ते हस्ते बिभ्रत् भेषजा भेषजा बिभ्रत् हस्ते हस्ते बिभ्रत् भेषजा बिभ्रत् भेषजा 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 बिभ्रते बिभ्रत् बिभ्रते बिभ्रत् भेषजा बिभ्रत् भेषजा भेषजा बिभ्रत् बिभ्रत् भेषजा वार्याणि वार्याणि भेषजा बिभ्रत् बिभ्रत् भेषजा वार्याणि भेषजा वार्याणि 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 भेषजा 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 वार्याणि भेषजा वार्याणि वार्याणि भेषजा भेषजा वार्याणि शर्म शर्म वार्याणि भेषजा भेषजा वार्याणि शर्म वार्याणि शर्म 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 वार्याणि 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 शर्म वार्याणि शर्म शर्म वार्याणि वार्याणि शर्म वर्म वर्म शर्म वार्याणि वार्याणि शर्म वर्म शर्म वर्म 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 शर्म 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 वर्म शर्म वर्म वर्म शर्म शर्म वर्म छब्दिर्वर्म शर्म शर्म वर्म छब्दिः वर्म छब्दिः छब्दिः छब्दिर्वर्म वर्म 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 छब्दिः
वर्मच्छब्दिरस्मभ्याम् अस्मभ्याम् छद्दिः छद्दिरस्मभ्याम् सद्यम् सदस्मभ्यम् छद्दिरस्मभ्यम् सद् यम् सद्यम् सद् यम् सदस्मभ्यम् अस्मभ्यम् सद् अस्मभ्यम् सद्यम् सदस्मभ्यामस्मभ्यम् सद् यम् सदिति यम् सद् दिवो वाराहमारुषम् कापर्दिनम् प्रेषम् रूपन्नमासानि त्वायामहे हस्ते बिभ्रद्भेषजो वार्याणि शर्म वर्मच्छब्दिरस्मभ्यम् सद्